दिव्यं बालिका सङ्कटारिणि महिषासुरमर्दिनि चण्डमन्त्राणि मधुकरं तुमेव माता सविता तुमेव तुमेव बन्धुः सखा तुमेव तुमेव तद्विणं तुमेव तुमेव सर्वं मम देव देव स्वाहा। इदं अनन्त वासुदेवां ॐ ध्येय सदा सवितृमण्डलमध्यवर्ती नारायण सरसहस्र विष्णु केरवाण कर्मकर कुणमान कीटहारी हिरण्यभक्त स्वाहा। अनन्त वासुदेवाय ॐ सर्वदेवेभ्यः स्वाहा। सर्वदेवेभ्यः ॐ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथतरं दुर्व्यं सुवितं लाङ्गं सन्तकदं चञ्चलं रत्न भुजबलाक्रान्त भूमण्डलं भक्ताभामरचारुगणजुगं नागेन्द्र चोडितं सङ्ग्रामे चपलं शशाङ्कधवलं श्रीकामपालं भजे। ॐ मधुतुलपुरावत भवत जालदं सूक्ष्मरूपा विचित्रं देवीमानन्दकन्द कनक तनुधरा सर्वसौभाग्यरूपा देहि मे भक्तिमुक्ति हरिपदकमले योगमायां स्मरामि स्वाहा। इदं जगन्नाथो सुरदिव्यै ॐ नीलान्द्रे शङ्खमतं स्वकमरत्नसिंहासनस्थं सर्वालङ्कारयुक्तं नवगन्धुचितं संस्थितं जाग्रतेन भद्राय वामभागे रथचरणयुक्तं ब्रह्म रुद्रेन्द्रवन्द्यं वेदानां सारमेकं सकलगुणयुक्तं ब्रह्मदारु स्मरामि स्वाहा। इदं जगन्नाथ बलभद्र सुभद्रादिपि।